अथ श्री पृथ्वी गीता षष्ठोऽध्यायः आत्म संयम योगः। मानव उवाच हे मातः सर्वलोकानां ज्ञानदीपे सनातनी श्रुत्वा सेवा महाधर्मं मनो मे हर्षमागतः किन्तु मनो नरस्वेतते चञ्चलं दृश्यते सदा काम क्रोधादिविर्मूढं कथं शान्तिं गमिष्यति लोभो मदश्च मोहश्च द्वेषो अहंकार एव च एतेषां निग्रहः कथ्य कथं साध्यो मनीषिभिः। पृथ्वी माता उवाच शृणुपुत्रे महाबाहो गुह्यं योग्यं सनातनं येनात्मा विजितः सम्यक् जीवनं दिव्यमश्नुते न जितेन्द्रिय मानवस्य न शान्तिर्न सुखं भवेत् न च धर्मे स्थिरा बुद्धिर न च प्रेम प्रवर्धते मनेव मनुष्याणां बन्धन मोक्षणं तथा अशुद्धे पतनं याति शुद्धे देवत्वमश्नुते यथा रश्मि विहीनोऽसो धावेत मार्गात् बहिर्मुखः तथा मनो अनियंत्रितं नयत्यघः पुनः पुनः यस्तु बुद्ध्या निगृहीतानि स्वमनः संयतस्तथा स एव जीवनरथस्य सारथिर्जय भाग भवेत्। कामो नाम महान् वह्निः तृष्णारूपेण वर्धते यल्लाभेते तावत् स न तृप्तिं लभते क्वचित् संतोषात् मृतपायेन शम्यतेयं हुताशनः अल्पेऽपि यः सदा तुष्टः स धन्यः स सुखी नरः। क्रोधो नाम महाघोरः शत्रुरन्तर्निवासकः क्षणमात्रेण बुद्धेश नाशं कर्तुं समर्थकः शमया शीतलत्वेन क्रोधबह्निः प्रशाम्यते यथा वर्षा जलो दीप्तो दावाग्निर्नश्यति क्षणात् लोभो नाम महापाशो बद्ध्वा चित्तं नियतः परद्रव्येषु यः सक्तः न कदापि सुखी भवेत् त्यागेन दान भावेन लोभबन्ध प्रणश्यति दातारं पूजयत्येव लोकः कालश्च सर्वदा अहंकारो महाशैलः ज्ञानमार्ग निरोधकः नम्रता तस्य भेत्री स्याद् गंगेव गिरिमध्यगा यो नम्रः स महान् लोके यो दर्पी स लघुः स्मृतः फलैर्नमन्ते वृक्षाश्च न निर्फला तरो तथा मोहः तम इति प्रोक्तो विवेकस्यापहारकः ज्ञानदीपे प्रकाशेन नश्यत्येव न संशयः द्वेषो विष समो ज्ञेयः प्रथमं द्वेषणं दहेत् पश्चात् अन्यान् विनाशाय प्रेरयित्यादि दारुणः प्रेमेव तस्य भेषज्यं मैत्री तस्य विनाशिनी यत्र प्रेमे प्रवर्धेत तत्र देशो न तिष्ठति वाणी रक्ष्यां प्रयत्नेन शस्त्रादपि भयानका वाक्पीडा हृदये घोरं वणमुत्पादयेत् ध्रुवम् सत्यं ब्रूयात् प्रियं ब्रूयात् हितं ब्रूयान्नरो बुधः कटुवाक्य परित्यागी प्रियः सर्वस्य जायते आहारोऽपि विशुद्धः स्यात् जीवनस्य प्रभावकः यादृशं भक्षते नित्यं तादृशी जायते मतिः शुद्धान्न शुद्धचित्तं च शुद्धकर्म प्रवर्तकं तस्मादाहार शौचं वे योगमार्गस्य कारणं प्रातः काले समुत्थाय स्मरेन्मातरमीश्वरं कृतज्ञतां समादाय दिनमारभते बुधः नित्यं स्वहृदयं पश्येत् दोषान् संशोधयेदपि आत्मपरीक्षणं नाम साधनानां परं स्मृतं यः स्वदोषान् विजानाति सुधारयितुं समः
अज्ञानी परदोषेषु सर्वदा रमते जनः एकान्ते कश्चिद्दासीनः शान्तचित्तो जितेन्द्रियः श्वासान् पर्यवेक्षेत योगाभ्यासो अयमुच्यते नदीव प्रवहन् मन्युः शनके शान्तिमाप्नुयात् धैर्येण संयमेनेव सिद्धिर्भवति नान्यथा यः सुखेन प्रमोदेत दुःखेन विषणो भवेत् समभावं समाश्रित्य स्थितिप्रज्ञः स उच्यते मानापमानयोस्तुल्य लाभालाभः समो नरः जयापजययोस्तुल्यः स योगी परिकीर्तितः आत्मसंयमयुक्तस्य सेवाधर्मः प्रोरोहति अशान्तचित्तस्य नित्यं धर्मोऽपि क्षीयते शनेः यथा कृषकः क्षेत्रं वेशोधनं कुरुते सदा तथैव मानवः चित्तं शुद्धये परिशोधयेत् हृदयं क्षेत्रे मित्युक्तं गुणबीजानि तत्र वे यादृशं बीजे मापवेत् तादृशं फलमश्नुते सत्यं बीजं दया बीजं प्रेम बीजं शुभप्रदम् एतानि रोपणीयानि सर्वदेव मनीषिभिः कामक्रोधाधिकं बीजं दुःख वृक्षस्य कारणं तस्मात् तदुःख नित्येव शुद्ध भूमि समाचरेत् आत्मजयो महाजयो न राज्य जय रूपकः स्वमनो विजयं नित्यं सर्वलोके जयं भवेत् देवलोकस्य योग्यता न जन्मान संपदा शुद्धचित्तत्वमेवात्र मुख्यं पात्रत्वकारणं यः संयम समायुक्तः सत्यप्रेमपरायणः सभावी युगो योग्यः स्यात्मं पुत्रप्रियः सदा अतः पुत्रः प्रयत्नेन स्वहृदयानि विशोधय आत्मसंयमयोगेन दिव्यमार्गं समाश्रियते इति मातुरे वचः श्रुत्वा प्रशान्तो विश्वमानवः पृथिवी महिम्नो जिज्ञासुः पुनः प्रश्नमथाकरोत् इति श्री पृथ्वी गीतायाम् आत्मसंयोग योगो नाम षष्ठो अध्यायः। ओम धरादेव्यै नमः। ओम धरादेव्यै नमः। ओम धरादेव्यै नमः।